आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविम् कामाक्ष्यां मृदुलस्मितां शुलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम् कारणपरचिद्रूपा काञ्चीपुरसीम्निकामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणसृणिपाशम् कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चीनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वम् पञ्चशरशास्त्रबोधनपरमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौळेः ऐकत्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं च कास्ति निगमानाम् श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानम् कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरशृङ्गारितमाश्रयामि काञ्चीगतम् गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तम् काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनाम् कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केळीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिमसर्वस्वसम्प्रदायेन अंकितशङ्करदेहाम् अङ्कुरितोरोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा
चिद्वपुषा काञ्चीपुरे केळिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्ची मनो मे मनसिज साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीम् अम्बुमयीमिन्दुमयीम् अम्बामनुकम्पमादिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्थिमितं तपस्यदुपकम्पम् पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम् श्वेतामन्थरहसिते शाता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीताकुचसीम्नि शाश्वती माता पुरतः कदा नु करवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीम् पुण्या कापि पुरन्ध्री पुङ्खितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखम् तटसीं निकम्पायाः तरुणिमसर्वस्वमाद्यमद्राक्षम् पौष्टिककर्मविपाकं पौष्पशरं सविधसीं निकम्पायाः अद्राक्षमात्तयौवनम् अभ्युदयं कञ्चिदर्धशशिमौळेः संश्रितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीमुपास्महे शम्भोः येन शिशुदीर्घलोचनं येनः परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितम् एवं पददूरमेकमवलम्बे स्मयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदम् दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषि काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहम् कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलं कशकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम् कुड्मलितकुचकिशोरैः कुर्वाणैः काञ्चीदेशसौहार्दम् कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसंभारैः अङ्कितकचेन केनचित्
अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् ऊरीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चितशिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचिपिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमालायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम् मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्देर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपी त्वमेव कामाक्षी बाधाकरीं भवाब्धेः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयां यन्तश्यशधरकलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठी निलयां वलयाङ्कसुन्दरीमम्बाम् शर्वादिपरमसाधकगुर्वानीताय कामपीठजुषे सर्वाकृतये शोणिम् अगर्वायास्मै समर्प्यते हृदयम् समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्यते किं नु तादात्म्यम् जन्तोस्तव पदपूजनसन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्भस्सु बम्भ्रमीति शिला कुण्डलिकुमारि कुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्ठम् कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुघाभवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुका चन्द्रसमाभां नमामि कामाक्षीम् अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रमन्त्रतन्त्रमय्यैः
अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधिसिराम् ऐक्षिशिपाशां कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गतिशोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयम् पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे परिणतिवतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पिता पदशिल्पां त्वां नमामि कामाक्षी आदिक्षन्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्ठचापदण्डां नेदिष्टामेव कामपीठगताम् तुष्यामि हर्षितस्मरशासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया प्रेमवती कम्पायां स्थेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा यूनाकेनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत्कोशगृहं भाति काञ्चिदेशगतम् स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम् दग्धषडध्वारण्यं दरदलितकुसुम्भसम्भृतारुण्यं कलये नवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चिवर्धमानाम् अतुलां करवाणिपारणामक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम् बाणसृणिपाशकार्मुकपाणिममुं कमपि कामपीठगतम् येणधरकोणचूडं शोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैः
बिम्बाधरचुम्बिमन्दहासमुखी संबाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परशिवमयललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम् रक्ष्योऽस्मि कामपीठी लासिकया घनकृपाम्बुराशिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे मूर्तिमतिमुक्तिबीजे मूर्ध्नि स्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपदोद्य इन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमथनपुण्यकोटी पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटी विहरतु करुणाविपाकपरिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयनजघनचरणेषु अवलोकितमवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्यन्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं कमपि परशिवोल्लासम् विद्ये विधातृविषये कात्यायनि कालिकामकोटिकळे भारति भैरवि भद्रे शाकिनि शाम्भवि शिवे स्तुवे भवती मालिनि महेशचालिनि काञ्ची खेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनि कपालिनि नमोऽस्तु देशिक इति किं शङ्के तत्तादृक्तवनुतरुणिमोन्मेषः कामाक्षि शूलपाणेः कामागमसमयतन्त्रदीक्षायाम् वेतण्डकुम्भडम्बरवैतण्डिककुचभरार्तमध्याया कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चन काञ्चीमधिकाञ्चिकाञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलमस्मदनुकूलाम् परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहम् परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम् दग्धमदनस्य शम्भोः प्रथीयसीं ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः मदजलतमालपत्रा वसनितपत्राकराधृतखनित्रा विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा अङ्केषु किनी गीते कौतुकिनी परिसरे च गायकिनी
जयसि सविधे अम्बा भैरवमण्डलिनी श्रवसि शङ्खकुण्डलिनी प्रणतजनतापवर्गा कृतबहुसर्गा ससिंहसंसर्गा कामाक्षि मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवणजलद्वैतण्डा समरोद्दण्डा धुतासुरशिखण्डा देवि कलितान्त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा उर्वीधरेन्द्रकन्ये दल्वीभरितेन भक्तपूरेण गुर्वीमकिञ्चनार्तिं खल्वीकुरुषे त्वमेव कामाक्षी ताडितरिपुपरिपीडन भयहरण निपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसि जगति त्वमेव कामाक्षी स्मरमथनवरणलोला मन्मथहेला विलासमणिशाला कनकरुचिचौर्यशीला त्वमम्बबाला कराब्जधृतमाला विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची कुङ्कुमरुचिपिङ्गमसृक्पङ्किलमुण्डालिमण्डितं मातः जयति तव रूपधेयं जपपटपुस्तकवराभयकराब्जम् कनकमणिकलितभूषां कालाय सकलहशीलकान्तिकलां कामाक्षि शीलये त्वां कपालशूलाभिरामकरकमलाम् लोहितिमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्चीसीमां च केऽपि कामाक्षी जलधिद्विगुणितहुतवः दिशादिनेश्वरकलाश्विनेयदलैः नളിनैर्महेशि गच्छसि सर्वोत्तरकरकमलदलममलम् सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्यम्बकेऽपि तव कृपया अन्तरपि बहिरपि त्वं जन्तुततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानम् कळमञ्जुलवागनुमितगळपञ्जरगतशुकग्रहौत्कण्ठ्यात् अम्बरदनाम्बरं ते बिम्बफलं शम्बरारिणान्यस्तम् जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेशदयिते जय जय चिद्गगनकौमुदीधारे आर्याशतकं भक्त्या पठतामार्या कटाक्षेण निस्सरति वदनकमलात् वाणी पीयूषधोरणी दिव्या।